व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्य आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। येषां सूत्राणाम् अद्य व्याख्यानं जायमानं वर्तते तानि सूत्राणि सन्ति। फलदन्तात् सप्तम्याः संज्ञायां कारनाम्नि च प्राचां हलादौ मध्याद् गुरौ बन्धे च विभाषा तत्पुरुषे कृति बहुलम्। एतानि सूत्राणि सन्ति यत्र अद्य विचारः जायमानं वर्तते। अद्य तावत् यः विचारः भवति तद्विषये अत्र कथनीयम् अस्ति यत् यथा जानन्ति एव भवन्तः पूर्वं काशिकादृष्ट्या विचारः भवति। अनन्तरं तावत् यः विचारः भवति स भाष्यदृष्टा भवति। फलदन्तात् सप्तम्याः संज्ञां सूत्रस्य कीदृशं व्याख्यानं काशिकायां वर्तते तद्विषये पूर्वं वदामः। हलन्तात् अदन्तात् उत्तरस्याः सप्तम्याः संज्ञायाम् अलुक् भवति। अर्थात् हलन्तं यत् प्रातिपदिकम् अदन्तं वा यत् प्रातिपदिकम् तस्मात् परा या सप्तमी भक्ति तस्याः अलुक् भवति। यदा समस्त शब्दः संज्ञायां भवेत्, यथा अत्र वर्तते युधिष्ठिरः, युधि स्थिरः इति युधिष्ठिरः। अत्र युध्यति इति युध्, अत्र हल धातु हलन्त धातु भवति, हलन्त शब्दः वर्तते युक् प्रत्ययान्तः। अत्र युध् इति शब्दात् युधि स्थिरः इति विग्रहे सप्तमी समासः भवति। सप्तम्याश्च अलुक् भवति अनेन सूत्रेण। तेन युधि स्थिर इति स्थिर घटकस्य सकारस्य षत्वे ष्टुत्वे च कृते युधिष्ठिरः इति शब्दः ज्येष्ठ पाण्डववाची भवति। एवं त्वचिसारः इति त्वचिसारः, त्वचिसार इति शब्दः तत्र वृक्षविशेषस्य वाचकः भवति। वंश इति नामधेयः यः वृक्षः तस्य वाचकः वर्तते त्वचिसार शब्दः, तथा संज्ञायां वर्तते। अत्रापि त्वच इति यत् हलन्तं पदं तस्मात् अत्र परा या सप्तमी विभक्ति तस्याः अलुक् भवति। तेन त्वचिसारः इति भवति। गविष्ठिरः इत्यत्र गवि युधिभ्यां स्थिरः इत्यत एव वचनात् अलुक् अत्र भवति इति
एवं वर्तते। अदन्तात् अरण्ये तिलकाः, अरण्ये माशकाः, वने किंशुकाः, वने हरिद्रकाः, वने बल्वजकाः, पूर्वाणे स्फोटकाः, कूपे पिशाचकाः एते शब्दाः अत्र दर्शिताः सन्ति। ये अदन्तात् ये शब्द तत्र वर्तते। हलदन्तात् इति किं? नद्यां कुक्कुटिका, नदी कुक्कुटिका अत्र लुक् न भवति। कथमिति? नदी शब्दः न च हलन्तः न च अदन्तः, अतः अस्मात् न भवति। भूम्यां पाशः, भूमिपाशः अत्रापि तथैव बोध्यम्। संज्ञायां किम्? अक्षषण्डः, औक्षेषण्डः, अक्षेषण्डः अत्र यद्यपि अक्षशब्दः अदन्तः वर्तते तथापि अक्षशौण्ड शब्दः संज्ञां न कथयति इति कृत्वा अत्र न प्रवर्तते। हृद्युभ्यां ङेः अर्थात हृद शब्दात् जीव शब्दात् उत्तर या ङी विभक्ति तस्याः अलुक् भवति। यदा हृदि स्पृशति इति हृदि स्पृक्, दिवं स्पृशति इति दिवस्पृक्। अत्र स्पृश शब्दः क्युप् प्रत्ययान्तः तस्मिन् परे अत्र हृदि शब्दः दिव शब्दः सप्तम्यन्तः या वर्तते। हृद शब्दात् विहिता या ङी विभक्ति, दिव शब्दात् विहिता या ङी विभक्ति तस्याः अलुक् भवति। अन्येन वार्तिकेन एवं रूपेण अत्र व्याख्यानम् एतत् सूत्रस्य काशिका ग्रन्थे वर्तते। अधुना पश्यामः वयं भाष्यग्रन्थे। भाष्यकारः अत्र किं वदति? भाष्यकारः पूर्वं हृद्युभ्यां ङे रूपसंख्यानम् इत्येव वार्तिकं प्रस्तौति। कथयति हृत शब्दात् दिव शब्दात् विहिता या ङी विभक्ति तस्याः अलुक् भवति। हृदय स्पृक् दिव स्पृक् इत्येव उदाहरणम् अत्रापि दत्तं वर्तते। अन्यार्थे च इति अपरं वार्तिकं वर्तते। अन्यार्थे चैषा सप्तमी द्रष्टव्या। हृदयं स्पृशति इति हृदि स्पृक्, दिवं स्पृशति इति दिव स्पृक् एवं रूपेण अन्यार्थे करणीयः। एतस्य तात्पर्यं किं भवति? स्पर्शनक्रियायां तावत् स्पर्शनक्रियायां हृदयस्य कर्मत्वं न तु अधिकरणत्वं। वृत्तिविषये द्वितीयार्थे सप्तमी अत्र करणीया भवति। अत्र हृदय शब्दस्य स्थाने हृत् इति आदेशः अत्र पद्दन्नो मास हृन् निशन् इत्यादि सूत्रेण अत्र छान्दसः हृदयस्य हृद आदेशः भवति। स्पृक् इत्येतत्तु भाषायामपि प्रयुज्यते, किन्तु हृदयस्पृक् इति प्रयोगः केवलं तत्र भवति, केवल वेदे एव प्रयुज्यते इति अत्र कैयटः प्रतिपादयति। अत्र वृत्तिविषये द्वितीयार्थे इति प्रतीकमादात्र नागेशः कथयति हृदयादिनिष्ठ संयोगानुकूल व्यापारवान् इत्यर्थे येषां प्रयोगाणाम् इष्टत्वात् इति रीत्या अत्र वक्तुं शक्यते। छान्दस इत्युक्ते लोकोऽपि तेषां दर्शनात् मासच्छन्दस् इति वार्तिके छन्दोग्रहणात् अत्र चिन्तनीयम्, अर्थात् अत्र छान्दस् ग्रहणस्य आवश्यकता नास्ति इत्यर्थः। फलदन्ताधिकारे गोरूपसंख्यानम्। फलदन्तात् इत्यधिकारे गोशब्दस्यापि ग्रहणप्रत्ययः करणीयो, न केवलं हलन्तात् अदन्तात् एव या सप्तमी तस्या अलुक् भवति। गोशब्दादौ विहिता या सप्तमी तस्यापि अलुक् भवति। हलदन्ताधिकारे गोरूपसंख्यानं कर्तव्यं गविष्ठिरः उच्यते। तथा करणस्य आवश्यकता नास्ति, न कर्तव्यं। तर्हि कथं प्रयोगः स्यात्? लुकः अवादेशः विप्रतिषेधेन, अर्थात् अत्र लुकः अवादेशः विप्रतिषेधेन, अर्थात् लुकोऽपि प्राप्नोति अवादेशो प्राप्नोति, किन्तु अत्र लुकम् विप्रतिषेधेन प्रबाध्य अवादेशः भवति इति रीत्या स्वयमेव तस्य समाधानं जायते। कथमिति? लुक् क्रियताम् अवादेशो वा क्रियताम् उभयोः प्राप्तिर्भवति। तो अवादेशो भविष्यति विप्रतिषेधेन। अवादेशे च कृते
हलन्तात् इत्येव सिद्धम्। अवादेशे कृते हलन्तम् इति भवति, तेन हलन्तादेव सिद्ध्यं। फलतः अत्र गवि इत्यस्य गो शब्दस्य ग्रहणस्य आवश्यकता एव नास्ति इति अत्र बोध्यम्। एतद्विषये कैयटः अपि कथयति, ननु च अवादेशः अन्तरङ्गः लुक् बहिरङ्गः इति कुतो विप्रतिषेधः, अपि च अन्तरङ्गान् अपि विधीन् बहिरङ्गो लुक् बाधते इति अवादेशेन न भाव्यम्। अर्थात् अवादेशः भवितुं न अर्हति, बहिरङ्गोऽपि लुक् तं प्रबाध्येत। एवं तर्हि अन्तरङ्ग बहिरङ्ग भावम् अनपेक्ष विप्रतिषेधः उच्यते। कृते च अवादेशे अलुका भाव्यम् इति लुकः प्रवृत्तिः संदिग्धा इति बाधकत्वमपि लुकः संदिग्धम् इति विप्रतिषेधोत्पत्ति इति। अर्थात् तात्पर्यं वर्तते, यदा अवादेशः भवति तदा तु अलुक् करणीयं, किन्तु लुकः प्रवृत्तिः अत्र संदिग्धः, बाधकत्वमपि लुकः संदिग्धम्। अतः अस्याम् अवस्थायाम् अत्र विप्रतिषेधः क्रियते। कश्चन अन्यः एतद्विषये भिन्नं वक्ति, अन्यत्वाहु किं व्यक्तिपक्षाश्रये एतद् विषयलक्षणस्य अचरितार्थत्वात् भाविहलन्तत्वाश्रयेण अलुकः लुकः बाधनात् अवादेशः अस्तु। अर्थात् जातिपक्षो भवति, व्यक्तिपक्षो भवति। तो जातिपक्षम् आश्रित्य अत्र एतद्विषय लक्षणस्य अचरितार्थत्वात् भाविहलन्तत्वम् आश्रयेण अत्र लुका आश्रयेण अत्र अलुका लुकः बाधनः, अलुका इत्यने अलुका अत्र लुकः बाधनं भवति। फलतः अवादेशः अस्तु। अथ जातिपक्षे यदा उच्यते तदा साम्प्रतिक हलन्तेषु सावकाशः अलुग अत्र अनुपजात निमित्तः न अलम लुकम बाधितुम्, अर्थात लुकम न बाधितुम् अत्र समर्थं न स्यात्। लुक् प्रवर्तताम् इत्येवं विधः अत्र विप्रतिषेधः अत्र भवति। एवं अत्र एतस्य विषये विचारः प्रवर्तितः। तत्र प्रदीपोद्योता ग्रन्थाभ्यामपि तद्विषये अत्र चिन्तनं कृतम्। लुकावादेशो विप्रतिषेधेन इति चेत् भूमिपाशेति प्रसंगः। अर्थात लुकः अवादेशः लुकम् तत्र विप्रतिषेधेन प्रबाध्य अवादेशः भवति इति भवतः यत् कथनं वर्तते, भूमिपाशेति प्रसंगः। लुकः अवादेशो विप्रतिषेधेन चेत् भूमिपाशेति प्रसंगः स्यात्। भूम्यां पाशः भूमिपाशः, भूम्यां पाशः भूमिपाशः इत्यत्रापि स्यात्। कथं जातौ पदार्थे दृशदि मासकादिषु साम्प्रतिक हलन्तेषु अलुकसावकाशः भाविहलन्तत्वाश्रयणेन न शक्नोति लुकं बाधितुम् अन्तरङ्गाणां च विधीनां बाधकः लुक इति मत्वा अत्र कथनं वर्तते। लुकः अवादेशः विप्रतिषेधेन तेन भूमिपाशे इत्यत्र अतिप्रसंगः, भूमिपाशः अत्र अतिप्रसंगः। कथम् अत्र यतो हि भूमिपाशः इत्यत्र भूमि आम् इति अवस्थायां यदा यण् भवति तर्हि भूम्याम् इति जायते। तो भूम्याम् इत्यवस्थायां भूम्य आम् अत्र हलन्तात् परः यकारः हल् भवति, तस्मात् परः अत्र आम् इति वर्तते। तर्हि अत्र दोषः स्यात्, अर्थात् अत्र अलुक् स्यात्। तर्हि भूम्यां पाशः इत्येव स्वरूपं स्यात्, भूमिपाशः इति न स्यात्। अतः एवं न वक्तव्यम्। अको अत इति वा तत्सन्ध्यक्षरार्थम्। एवं तर्हि अविशेषेण सप्तम्याः अलुकम् उक्त्वा अको अतः इति वक्ष्यामि। अको अतः इत्यस्य किं तात्पर्यं भवति? अर्थात् अको अतः इति नियमार्थं कर्तव्यम्। अको अतः इति वक्ष्यामि, तन्नियमार्थं भविष्यति अकः अत एव भवति। अर्थात् अक इत्युक्ते अ इ उ रि लृ इत्यस्मात् चेत् अलुक् भवति, तर्हि अकारादेव
सप्तम्याः लुग् भवति इकार उकार इत्यादि न भवति इत्येव रूपेण अत्र कल्प्यते। तत्सन्ध्यक्षरार्थं तेन सन्ध्यक्षराणां सिद्धं भवति। तो तद् कथनं वर्तते कस्य सन्ध्यक्षराणां कृते सन्ध्यक्षराणि सन्ति ऐ औ ए उ इत्येव रूपेण उच्यते सिद्ध्यति कार्यं तु सिद्धं स्यात् इति सूत्रं तर्हि विद्यते सूत्रभेदः अत्र स्यात् तदा उच्यते भवतु नाम सूत्रभेदस्य आपत्तिः भवति चेत् तर्हि यथा न्यासमेव अस्तु यथा सूत्रस्य रूपं वर्तते तथैव सूत्रस्य रूपम् अस्तु तदा उच्यते ननु चोक्तं हलन्ताधिकारे गोरूपसंख्यानं निपातनात् भवति अर्थात् तत्र सप्तम्याः लुग् गवि इत्यत्र निपातनात् सिद्ध्यति। निपातनं किं गविष्ठिरशब्दः विदादिषु पठ्यते गविष्ठिरशब्दः विदादिगणे पठितः वर्तते असकृत खल्वपि निपातनं क्रियते गविदिभ्यां स्थिरः अत्र पाठं विनापि अत्र तथा कल्प्यते गविदिभ्यां स्थिरः इत्यत्र येन सूत्रेण अत्र गवि इति अत्र युधि इति एव रूपेण अत्र एतस्य निपातनात् अलुग् भवति इत्थमत्र चिन्तितम्। अग्रे तावत् सूत्रं वर्तते कारनाम्नि च हलादौ कारनाम्नि च प्राचां हलादौ कारनाम्नि च प्राचां हलादौ इति सूत्रविषये तावत् कथयति तत्र काशिकाकारः सः कथयति प्राचां देशे यत् कारनाम कारनाम इत्युक्ते अत्र यत् कार्यं कर एव कारः करः तत्र राजग्राह्यः भागः स एव कारः कारनाम इत्यत्र तत्र राज्ञा गृहीतः यः भागः सः कर इति पदेन उच्यते करेव कारः भवति। तो प्राचां देशे यत् कारनाम कारनाम इत्युक्ते राजग्राह्य द्रव्यं राज्ञा ग्राह्य द्रव्यं तत् कर इति उच्यते तत् कारनाम एव हलादौ उत्तरपदे हलदन्तात् उत्तरस्याः सप्तम्याः अलुग् भवति यथा कूपे शाणं दृशदिमाशकः हले द्विपदिका हले त्रिपदिका एवं रूपेण। तो अत्र कारनाम इति इत्युक्ते अत्र कार एव कारः यथा पूर्वमुक्तं प्रज्ञादित्वात् तथा अण् प्रत्यये कृते सति एवं वर्तते। तो मणिभिः पशुपालैः कर्षकैश्च कल्पितः यः राजग्राह्यः भागः स एव कर इति पदेन उच्यते। तो कूपे शाणं कूप विषये अत्र शाणं भवति दृशदि विषये माशकः भवति हल विषये द्विपदिका भवति त्रिपदिका वा भवति। तो एवं कूप शब्दात् दृशद शब्दात् हल शब्दात् अत्र कारनाम्नि परे अत्र कारनाम्नि हलादौ उत्तरपदे परे अत्र हलन्तात् अदन्तात् वा परं परा यः सप्तमी विभक्ति तस्याः अलुग् भवति। तेन कूपे इत्यत्र सप्तम्याः अलुग् कूपे शाणमिति भवति दृशद् इति अत्र लुकि कृते दृशदिमाशकः भवति हले इत्यत्रापि सप्तम्याः अलुगिसते हले द्विपदिका हले त्रिपदिका एवं भूतानि उदाहरणानि अत्र सिद्ध्यन्ति। अग्रे तावत् तत्रैव लिखितं कारविशेषस्य संज्ञा एताः कारविशेषसंज्ञाः सन्ति तत्र पूर्वेणैव सिद्धे नियमार्थम् इदं यद्यपि हलदन्तात् सप्तम्याः संज्ञामिति सूत्रेणैव एतस्य सिद्धिः स्यात् तर्हि एतस्य सूत्रस्य का आवश्यकता तदा उच्यते नियमार्थमिदम् एते च त्रयः नियमविकल्पाः अत्रेष्यन्ते कारनाम्न्येव प्राचामेव हलादावेव एवं अत्र
अत्रात् हलदन्तात् कारनाम्नि विषये अत्र सप्तम्याः अलुक् भवति। अत्र अतएव अत्र कार विशेषस्य संज्ञायते तत्र पूर्वेण विशद्ये इदं सूत्रं नियमार्थं भवति। तो अत्र त्रयः नियमाः विकल्पेन कथ्यन्ते कारनाम्नेव भवन्ति। अग्रे तत्र प्राचामेव मते भवन्ति। एवं हलादौ एव हलादौ उत्तरपदे परे एव भवन्ति। एवं एतानि एते त्रयः नियमविकल्पाः अत्र कल्पिताः वर्तन्ते। कारनाम्नीति किम्? अभ्यर्हिते पशुः, अभ्यर्हित पशुः। अत्र कारनाम शब्दः अत्र अभ्यर्हित शब्दः नास्ति। कारात् अन्यस्य एतद्देयस्य नाम वर्तते। कारात् अन्यस्य एतद्देयस्य वर्तते। प्राचामिति किम्? यूथे पशुः, यूथ पशुः। अत्र प्राचां कथनं नास्ति, सामान्य कथनं वर्तते, अतः अत्रापि न भवति। हलादौ एव किम्? अविकटे उरणः। तो अविकटे इत्यत्र अविकटे उरणः, अविकटोरणः। अत्र उरण शब्दः यः वर्तते सः अजादिः वर्तते। तर्हि अजादौ उत्तरपदे न भवति। अत्र हलदन्तात् इत्येव नद्यां दोहिनी, नदी दोहिनी अत्रापि न भवति। यतोहि अत्र न तु हलन्तः अदन्तः भवति, न तु हलन्तः भवति, नदी शब्दः। तस्मात् हेतुः अत्र न प्रवर्तते। तो एवं अत्र काशिका ग्रन्थे एतत् सूत्र विषये विचारः समागतः। अधुना भाष्ये एतद् विषये वयं चिन्तयामः। कीदृशं चिन्तनम् अत्र वर्तते? अत्र उच्यते भाष्यकारेण किमियं प्राप्ते विभाषा आहोषित अप्राप्ते। या विभाषा पाचामि कथनेन अत्र वैकल्पिकी स्थितिः भवति। तर्हि इयं विभाषा या वर्तते सा प्राप्ते विभाषा आहोषित अप्राप्ते। प्रश्नः भवति कथं च प्राप्ते कथं च अप्राप्ते। यदि संज्ञायाम् इति वर्तते तदा प्राप्ते। यतोहि हलदन्तात् सप्तम्या इति सूत्रेण अत्र संज्ञायां प्राप्तः वर्तते। अयं नियमः कार्यमिदं प्राप्तं वर्तते, तर्हि प्राप्तविभाषा स्यात्। अथ निवृत्तं यदा संज्ञायाम् इति निवृत्तं वर्तते तदा अप्राप्तविभाषा वर्तते। तदा प्रश्नः भवति कश्चात्र विशेषः? प्राप्तविभाषा प्राप्ते वा विभाषा भवेत्, अप्राप्ते वा विभाषा तु विभाषैव। एतद्विषये अत्र चिन्तनीयमस्ति। अत्र कैयटस्य व्याख्यानम् अत्र अवलोकनीयमस्ति। यथा कार विषये तु पूर्वमेव अस्माभिः कृतं। कारः नाम स्वामिग्राह्यः भागः, स्वामी इत्युक्ते राजग्राह्यः भागः। यदि संज्ञायाम् इति वर्तते इति विषये अत्र कैयटः कथयति संज्ञाग्रहणानुवृत्तौ रूढो यः कारः नियतद्रव्यः नियतपरिमाणः तस्य ग्रहणेन अत्र भाव्यं यस्तु साम्प्रतिकः कारः केनचित् एव उत्पादितः तस्य ग्रहणः भावः अर्थात् तस्य ग्रहणं न भवति। तत्र पूर्वेण सूत्रेण अर्थात् हलदन्तात् सप्तम्याः संज्ञाम् इति सूत्रेण नित्यम् अलुकि प्राप्ते विकल्पेन अत्र इदं सूत्रम् अत्र सम्पाद्यते अलुक। अथ संज्ञाग्रहणं नानुवर्तते चेत् संज्ञाग्रहणस्य अनुवृत्तिः अत्र न भवति तस्मिन् सूत्रे। तर्हि पूर्वप्रतिषेधाच्च संज्ञायां नित्ये न अलुकाभाव्य अर्थात् संज्ञा विषये तत्र नित्यः अलुक अत्र विहितः स्यात्। तदा साम्प्रतिक काराभिधायिनी अप्राप्तः विभाषा अत्र भवति, तेन अलुक विधीयते इति पक्षे अवतिष्ठते। अर्थात् पक्षे एवभूतः निश्चयः भवति। तस्मिंश्च पक्षे कारनाम्नि इति नाम शब्दः व्यपदेशमात्राभिधायी अर्थात् व्यपदेश मुख्य व्यवहार मात्रस्य बोधकः भवति। एवं रूपेण अत्र कल्पितम्। अग्रे तत्र वार्तिकं वर्तते कारनाम्नि वा वचनार्थं चेत् अजादौ अतिप्रसंगः अर्थात् कारनाम्नि अत्र विकल्पेन चेत् अत्र विधानम् उच्यते
तर्हि अजादौ अतिप्रसंगः भवति। अजादि प्रत्यय विषय अतिप्रसंज्ञा स्यात्। इहापि प्राप्नोति अविकटे उरणः दातव्यः अविकटोरणः अत्रापि स्यात्। अतः प्राप्ते विभाषा अत्र न स्वीकरणीया। तदा उच्यते अस्तु तर्हि अप्राप्ते विभाषा स्वीक्रियते। अविकटोरणः इत्यस्य किं तात्पर्यम्? तो अविकटोरणः इत्यत्र अवीनां संघातः अविकटः। अत्र संघाते अविशब्दात् तत्र कटच् प्रत्ययः तेन अविकटः इति भवति। उरण शब्दः मेषस्य वाचकः। तो कार्यविशेषस्य रूढिः इयं वर्तते। अत्र पूर्वेण अत्र अलुक् भवति तेन अविकटोरणः इति भवति। प्राचाम् इति चैतत् उभयथा व्याख्यायते। प्राचाम आचार्याणां मतेन हलादौ उत्तरपदे कारणाम्नि अलुक् भवति न अन्येषां विकल्पः संपद्यते। व्यवस्थित विभाषा च विज्ञायते। तेन प्राग्देशे कारणाम्नि हलादौ इत्यादि में जो है इसका जो है स्थिति यह है कि कार्य विषय जो है प्राचाम, इसका जो क्षमता प्राचाम इति च उभयथा व्याख्याते। प्राचाम आचार्याणां मतेन हलादौ उत्तरपदे कारणाम्नि अलुक् भवति न अन्येषाम् इति प्रथमः विकल्पः संपद्यते। अग्रे तावत् व्यवस्थित विभाषा च विज्ञायते। तेन प्राग्देशे कारणाम्नि हलादौ नित्यम् अलुक् भवति। देशान्तरे तु कारणाम्नि लुगे भवति यूथ पशु, अर्थात तत्र अलुक् न भवति। अथवा प्राचाम देशे यत् कारणाम तत्र हलादौ उत्तरपदे अलुक् भवति न तु देशान्तरे भवति। ईथ पशी इति सामर्थ्यात् तेन देशभेदेन लुक् अलुक् लुग् अलुकोः व्यवस्थापनात् अत्र विकल्पः संपद्यते। यूथ पश्वादयः उदग् देशे काराः हले द्विपदिकादाः प्राग् देशे अविकटोरणादयः प्राग् उदक् वर्तते। एवं रूपेण कैयटः एतस्य विषये स्वीयं समाधानं स्वीयं विचारम् अत्र प्रास्तौत। अग्रे तावत् वार्तिकग्रन्थः वर्तते अप्राप्ते समास विधानम्। यदि अप्राप्ते समासः विधेयः प्राप्ते पुनः सति संज्ञाम् इत्येव समासः स्यात्। अर्थात यदि अप्राप्ते समासः अनेन कारणाम प्राचाम हलादौ इति सूत्रेण उच्यते तो प्राप्ते पुनः सति यदा पुनः प्राप्तः भवति तर्हि अत्र संज्ञायाम् इत्येव समासः स्यात्। अर्थात संज्ञायाम् इति सूत्रेण अत्र समासः स्यात्। उच्यते नैष दोषः एतदेव ज्ञापयति भवत्यत्र समास इति। अत्र समासः तु भवति यदयं कारणाम्नि सप्तम्याः अलुकं शास्ति तेन समासस्तु भवत्येव इति निश्चीयते। यद्यपि अत्र तावत् कार ज्ञापकात् समासः स्यात्। अत्र ज्ञापकः यतोहि अलुक् भवति अतः ज्ञापकात् समासः भवति किन्तु स्वरः न स्यात्। यदि तत् सप्तमी पूर्वपदं प्रकृति स्वरं भवति इति लक्षण प्रतिपदोस्य ग्रहणम् इति उच्यते तदा नैव अत्र अनेन स्वरेण भवितव्यम्। कथं न स्वरं भवितव्यम्? किं तर्हि सप्तमी हारिणौ धर्म्ये अहरणे इत्यनेन अत्र स्वरेण भवति। अर्थात् अनेन सूत्रेण अत्र स्वर विधानं भविष्यति। इदं यत् सूत्रं वर्तते सप्तमी हारिणौ धर्म्ये अहरणे तत्र इदं यत् सूत्रं तत् कुत्र स्वर विधानं करोति तावत् विचारणीयं वर्तते। यतोहि सप्तमी हारिणौ धर्मे इति यत् सूत्रं वर्तते समास्वर विधायकम् एतदपि सूत्रमस्ति। एतत् सूत्रं तावत् सप्तम्यन्तं हरिणवाचि च यत् पदं पूर्वपदं तत् आद्युदात्तं भवति। अर्थात पूर्वपदस्य आद्युदात्त विधानं करोति इदं सूत्रम्। कैसे उदात्त विधानं करोति? अत्र
उच्यते तत्र सप्तम्यन्तं हारिवाचि हारिवाचि इति पदं यत् भवति कदा भवति धर्मे परे धर्मे शब्दे परे देयं यः स्वीकरोति स हारि इत्युच्यते। हारि शब्द हारि इति शब्दस्य किं तात्पर्यं भवति देयं यः स्वीकरोति यद् देय वस्तु तद् यः स्वीकरोति स हारि इत्युच्यते। तो धर्मे भी अत्र जय श्री राम धर्म्यम् इति आचार नियतं भवति। धर्म इति आचार नियतं एवं रूपेण अत्र एतस्य विषये चिन्तितमस्ति। तो अत्र सप्तमी हरणौ धर्मे आहरणे अर्थात धर्म विषये आहरण विषये अत्र स्वर विधान भवति अर्थात पूर्वपदस्य आदिदात्त विधानं भवति। पुनः संग तत्र विचारः आयते किंच भो संज्ञा अपि लोके क्रियन्ते किं लोके संज्ञाः अपि क्रियन्ते न लोकाः संज्ञासु प्रमाणं किं लोकाः संज्ञासु प्रमाणं न भवति उचित लोके च कारणां संज्ञा लोपेऽपि कारणाम् इति संज्ञा वर्तते तस्मिन् विषये तस्य सूत्रस्य प्रवृत्तिः भवति। पुनः प्रश्नः भवति ननु चोक्तं कारणाम्नि वाचनार्थं चेद अजादौ अतिप्रसंगः कारणाम्नि वा वचनार्थं चेत अर्थात कारणानि विकल्प विधानाम चेत अपेक्षितं तर्हि अजादौ अतिप्रसंगः स्यात् अजादि विषये प्रसंगः स्यात् उच्यते नैष दोषः सः दोषः अत्र न भवितुमर्हति। कथं योग विभागः सिद्धम् अत्र योग विभागः क्रियते कथं योग विभागः क्रियते योग विभागः करिष्यते कारणाम्नि च प्राचाम् इति एकः योगः ततः हलादौ इति द्वितीयः योगः। तो हलादौ च कारणाम्नि च सप्तम्याः अलुग् भवति इति अर्थः तत्सम्पद्यते। इदम् इदानीं किमर्थम् उच्यते नियमार्थम् हलादौ एव कारणाम्नि सप्तम्या अलुग् भवति न अन्यत्र क्वचमाभूत् अविकटे उर्णः दातव्यः विकटोर्णः इत्यत्र स्यात्। तो एवं एतस्य विषये विचारः अत्र भाष्यग्रन्थे कृतः वर्तते। अग्रे सूत्रं वर्तते मध्याद् गुरौ मध्याद् गुरौ इति सूत्रस्य तात्पर्यमस्ति यत् मध्य शब्दात् उत्तरा या सप्तमी विभक्ति तस्याः अलुग् भवति कदा अलुग् भवति गुरौ उत्तरपदे गुरु शब्दे उत्तरपदे परे तेन मध्ये गुरु इति भवति। एवं अन्ताच्चेति वक्तव्यम् इति वार्तिकं वर्तते। अन्त इति शब्द घटकः यत् घटकं यत् पूर्वपदं तत्र तस्मात् विहिता या सप्तमी विभक्ति तस्याः अलुग् भवति। एवं अत्र उत्तरपदत्वम् अत्र सम्यक्। एवं अध्यात् गुरौ इति सूत्रस्य विषये अत्र चिन्तनं वर्तते। अग्रे तावत् अन्ताच्चेति वक्तुम् अन्ते गुरु सप्तमी इति योग विभागात् अत्र समासः भवति। अत्र सूत्रे केवलम् एकमेव वाक्यं भाष्ये आगतं गुरावन्ताच्चेति वक्तव्यम् अर्थात गुरु इति उत्तरपदे परे यः अन्त शब्दः तस्मात् विहिताया सप्तमी विभक्ति तस्याः अपि अलुग् भवति तेन अन्ते गुरुः इति सिद्ध्यते। अग्रे तावत् सूत्रं वर्तते बन्धे च विभाषा। बन्धे च विभाषा इति सूत्रविषये अत्र कथयति काशिकाकारः बन्धे इति घयन्तः गृह्यते। बन्धे इति शब्दः घयन्तः अर्थात घय प्रत्यान्तः भवति। तस्मिन् उत्तरपदे हलन्तात् अदन्तात् उत्तरस्याः सप्तम्याः विभाषा लुक् इति कल्पेन अत्र लुक् भवति। जय श्री राम। एवं अत्र एतस्य विषये अत्र चिन्तितं वर्तते। तेन हस्ते बन्धः हस्तबन्धः चक्रे बन्धः चक्रबन्धः उभयत्र विभाषा इयम् अर्थात प्राप्त विभाषा स्वांगादि बहुव्रीहौ पूर्वेण नित्यम् अलुक् प्राप्नोति।
तत्पुरुषे स्वांगावस्था स्वंगात अस्वांगाच्च नेन सिद्ध बध्नातिषु इति एकेन तत्र तो तेषां विषयेपि अत्र तथा चिन्तनम् आवश्यकं भवति। अत्र उभत्र विभाषा इयम् इति स्वीक्रियते। स्वांगाद्धि बहुव्रीहौ पूर्वेण नित्यम् अलुक् प्राप्नोति। स्वांगात् यदा बहुव्रीहि समासः तदा पूर्वेण नित्यम् अलुक् प्राप्नोति। तत्पुरुषे तु स्वांगात् अस्वांगाच्च नैन सिद्धबध्नादिषु इति प्रतिषेधः तत्र प्राप्नोति। हलन्तादिषु केव अत्र कार्यं स्यात्। हलदन्तादित्येव अर्थात् हलन्तात् अदन्तात् तेन गुप्तिबन्धः अत्र यत्र न भवति एवं रूपेण तत्। तो इत्थम् एतस्य सूत्रस्य विषये चिन्त्यते। अत्रैव वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः कथयति स्वाङ्ग्रहणम् अनुवर्तते उताहो न। स्वाङ्ग्रहणम् इत्यस्य अनुवृत्तिः कथं स्यात् इति पूर्वम् एवं विचारणीयं। भवतूनां स्वाङ्गस्य जय श्री राम। किन्तु स्वाङ्ग् इति शब्दः कुत्र पठ्यते? उच्यते अमूर्धमस्तकात् स्वाङ्गादकामे इत्यस्मात् सूत्रात् स्वाङ्गात् इत्यस्य अनुवृत्तिः यत्र भवितुमर्हति इति विचार्य एव उक्तं वर्तते। यत् स्वाङ्ग्रहणम् अनुवर्तते उताहो न अनुवर्तते। किं चातः किं स्यात् तस्य पदस्य अत्र अनुवृत्तौ उच्यते यदि अनुवर्तते सिद्धं हस्ते बन्धः हस्तबन्धः चक्रे बन्धः चक्रबन्धः। किन्तु यदा अत्र अनुवर्तते स्वाङ्ग्रहणं तर्हि हस्ते बन्धः हस्तबन्धः इत्यस्य सिद्धिः स्यात्। किन्तु चक्रे बन्धः चक्रबन्धः इत्यस्य सिद्धिः न स्यात्। अथ निवृत्तं तो सिद्धं चक्रे बन्धः चक्रबन्धः हस्ते बन्धः हस्तबन्धः इति न सिद्ध्यति। उच्यते किं प्रयोजनम्? तो एवम् अत्र चक्रे बन्धः चक्रबन्धः इत्यस्य हस्ते बन्धः हस्तबन्धः इति न सिद्ध्यति। किं कारणं? नैन सिद्धबध्नादिषु इति प्रतिषेधः अत्र प्राप्नोति। एतद्विषये उच्यते नैष दोषः। अयं दोषः नास्ति। कथं? सर्वत्रैव उत्तरपदाधिकारे तत्पुरुषे कृति बहुलम् इति प्राप्ते नैन सिद्धबध्नादिषु इति प्रतिषेधः उच्यते। कारणम् इत्थं वर्तते। एतद्विषये अग्रेपि तत्र चिन्तनमस्ति। सर्वत्रैव उत्तरपदाधिकारे तत्पुरुषे कृति बहुलम् इति प्राप्ते नेन सिद्धबध्नादिषु इति प्रतिषेधः उच्यते। यत्र यत्र एतस्य तत्पुरुषे कृति बहुलम् इति सूत्रस्य प्राप्तिर्भवति तत्र तत्र सर्वत्र नेन सिद्धबध्नादिषु इति प्रतिषेधः सर्वत्र उच्यते। तो एवं अस्याम् अवस्थायाम् अत्र एवं समाधानं दत्तं वर्तते। अत्रैव उच्यते यत् सर्वत्रैव उत्तरपदाधिकारे तत्पुरुषे कृते प्राप्ते नेन सिद्धबध्नादिषु प्रतिषेधम् उच्यते। तस्मात् नित्ये प्राप्ते इयं विभाषा आरभ्यते इत्युच्यते। इत्थम् एतस्य विषये विचारः वर्तते। अग्रे उच्यते एवमपि न ज्ञायते कस्मिन् विषये विभाषा कस्मिन् विषये प्रतिषेधः। यतो हि प्रतिषेधो भवति विभाषा भी भवति। तो कस्मिन् विषये प्रतिषेधः भवति कस्मिन् विषये विभाषा भवति इति प्रश्नः उदेति। तदा उच्यते अत्र घयन्तस्य इदं बन्ध शब्दस्य गः। अत्र बन्ध शब्दः यः वर्तते स घयन्तः बन्ध्यते इति बन्धः। प्रतिषेधेषु धातुग्रहणं प्रतिषेध विषये धातुग्रहणं वर्तते। तेन घयन्ते विभाषः अन्यत्र प्रतिषेधः। घयन्ते हेतु हि विभाषा शब्दः उभयस्य तत्र बोधकः भवति। विकल्पविधानस्यापि निषेधस्यापि तथैव उच्यते। अत्र घयन्तस्य इदं बन्धशब्दस्य ग्रहणं प्रतिषेधेश्च धातुग्रहणं भवति। तेन घयन्ते विभाषा
अन्यत्र च प्रतिषेधः भवेत्। एवं अत्र इत्थं व्याख्यानं जातम्। अग्रे सूत्रं वर्तते तत्पुरुषे कृति बहुलम् इति सूत्रं वर्तते, यस्य विषये पूर्वं चिन्तनमपि प्रसंगात् समागतम् आसीत्। तत्पुरुषे कृति बहुलम् इति सूत्र विषये काशिकाकारः अधिकं न वक्ति। सः कथयति तत्पुरुषे समासे कृदन्ते उत्तरपदे या सप्तमी विभक्ति तस्याः बहुलम् अलुक् भवति, अर्थात कदाचित् भवति कदाचित् न भवति। यथा स्तम्भे रमः कर्णे जपः, तो स्तम्भे रमते कर्णे जपते इत्यादि समासः समास्यते स्तम्भे रमः कर्णे जपः इति भवति। अत्र या सप्तमी विभक्ति तस्याः तत्पुरुषे कृति बहुलम् इति सूत्रेण अलुक् भवति। अत्र कृत शब्दः कृदन्तः। अत्र स्तम्भे रमः रमते इति रमः, स्तम्भे रमः इति तत्र रमशब्दः तस्य धातु अत्र भवति। तो तेन अत्र स्तम्भे रमते इति स्तम्भे रमः, कर्णे जपति इति कर्णे जपः। अत्र सर्वत्र अत्र एवं एतस्य प्रयोगस्य विषये अत्र चिन्तनं भवति। न च भवति कुरुचरः मद्रचरः, अत्र न भवति। अत्र तदपेक्षया तस्य अधिकस्य दूषितत्वात् कृतं जायते। तो इत्थम् एतस्य सूत्रस्य विषये अत्र विचारः सञ्जातः। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्यकारः कथयति तत्पुरुषे कृति बहुलम् अकर्मधारये। तत्पुरुषे कृति बहुलम् इति सूत्रं यत् प्रवर्तते अत्र अलुक विधानार्थं तत्र अकर्मधारये भवति, कर्मधारये न भवति। तत्पुरुषे कृति बहुलम् इत्यत्र अकर्मधारये इति वक्तव्यम्, अर्थात् कर्मधारय भिन्ने तत्पुरुषे एतत् सूत्रं प्रवर्तते। इयमाभूत परमे कारके परम कारकः इति न भवति। उच्यते न वक्तव्यम्। अत्र उच्यते बहुलवचनात् न भविष्यति। अत्र बहुलं कथनम् इति वर्तते, अत्र बहुलग्रहणात् अत्र न भवति। यतो बहुल शब्दस्य तात्पर्यं वर्तते क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यत् एव। एवं बाहुल्यस्य प्रतीति जायते। तो प्रकृतत्वात् अलुकि इति विशेषः अकारस्य लुकोऽपि जातः विशेषणे वर्तते। तो इत्थम् अत्र विचारपरम्परायां तावत् वार्तिककारः तत्र भाष्यकारः कथयति अथ किमर्थं लुग अलुग अनुक्रमणं क्रियते न तत्पुरुषे कृति बहुलम् इत्येव। अर्थात् अत्र लुग अलुग अनुक्रमणं कथं क्रियते इति प्रश्नः भवति। किमर्थं लुग अनुग्रहणं क्रियते न तत्पुरुषे कृति बहुलम् इत्येव सिद्धं स्यात्। तदा उच्यते लुग अलुग अनुक्रमणं बहुलवचनस्य अकृत्स्नत्वात्। अर्थात् यद लुग अलुग एतेषाम् अनुक्रमणं वर्तते तत्र बहुलवचनस्य अकृत्स्नत्वात्, बहुलवचनस्य तत्र कृष्णत्वं नास्ति। यदि अकृत्स्नं बहुलवचनं तर्हि अनेन कृतम् अकृतं तत् सर्वमपि स्यात्। उच्यते यद अकृत्स्नं बहुलवचनम् एवं अत्र उच्यते यदि अकृत्स्नं बहुलवचनं यदनेन कृतम् अकृतं तत् एवं तर्हि न ब्रूमः अकृत्स्नमिति। कृत्स्नं च कारकं च साधकं च निवर्तकं च यद अनेन कृतं तदेव सुकृतं तत्। पुनः अत्र प्रश्नः भवति किमर्थं तर्हि लुग अलुग अनुक्रमणं क्रियते। किमर्थं क्रियते लुकः अलुकश्च अनुक्रमणं। तदा उच्यते भूयांसि उदाहरणानि एतेषाम् अनयोः वर्तन्ते। उदाहरण भूयस्त्वात् इत्युच्यते। ये ते खलु अल्प
विधयः सुपरिगृहीताः भवन्ति तेषां लक्षणं प्रपञ्चं च ते वै खल्वपि विषयाः सुप्ताः। यद्यपि एतेषाम् अकृष्णं कृष्णं च उभयविधं तत्र विचारः भवितुमर्हति इति विलोक्यते। तो इत्थम् अग्रे तावदुच्यते एवं तर्हि न ब्रूमः कृष्णमिति कृष्णं च कारकं साधकं च निवर्तकं च यत् अनेन कृतं सुकृतं तत् किमर्थं तर्हि लुग अनलुक्रमणं क्रियते तदा उच्यते उदाहरणभूयि स्यात्। अनेकानि उदाहरणानि सन्ति। ते वै खल्व विधयः सुपरिगृहीताः भवन्ति। ये विधयः भवति अपि गृहीताः भवन्ति। तो एवं अग्रे तावदुच्यते तद्विषये ते वै खल्वपि विधयः सुपरिगृहीताः भवन्ति। ते अपि विधयः सुपरिगृहीताः भवन्ति। के ते सुपरिगृहीताः भवन्ति? येषां लक्षणं प्रपञ्चश्च। येषां लक्षणो वर्तते प्रपञ्च अर्थात् विस्तारः। तेषां साधुत्व विचारोऽपि तथा वर्तते। केवलं लक्षणं केवलः प्रपञ्चो वा न तथा कारकं भवति। केवलं लक्षणं केवलश्च प्रपञ्चः किं भवति? केवलः लक्षणः केवलं च प्रपञ्चः अत्र किं न भवति? तत् न तथा कारकं भवति। तत् कारकमेव न भवति। अवश्यं च खल्वपि अस्माभिः इदं वक्तव्यं बहुलम् अन्यतरस्याम् उभयथा एकस्याम् इति। तो सर्ववेद पारिषदम् इदं शास्त्रं तत्र एकः एव पन्थः अत्र शास्त्रे नैव आस्थातुं शक्यः। तत्र नैकाः पन्थाः शक्यः आख्यातुं। यतो हि यानि यानि शास्त्राणि सन्ति तानि सर्वाणि शास्त्राणि आदाय तेषां विषये अन्वाख्यान एतस्य शास्त्रस्य प्रवृत्तिः वर्तते। अतएव सर्ववेद पारिषदम् इदं शास्त्रं केवलम् एकं वेदम् आदाय तस्य प्रवृत्तिर्नास्ति। तत्र नैकाः पन्थाः शक्यः आख्यातुम्। अर्थात् एकः एव पन्थः तत्र न शक्यः आख्यातुं। सर्वे पन्थाः ये सन्ति तेषां समेषां व्याख्यानम् उचितं वर्तते इत्येवं रूपेण अत्र प्रतिपादितवान् भाष्यकारः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।